ॐ श्री भगवानुवाच ऊर्ध्वमूलम् ऊर्ध्वमूलम् अधःशाखम् अधःशाखम् अश्वत्थम् अश्वत्थम् प्राहुरव्ययम् प्राहुरव्ययम् छन्दांसि छन्दांसि यस्य पर्णानि यस्य पर्णानि यस्तं वेदस यस्तं वेदस वेदवित् वेदवित् ऊर्ध्वमूलम् अधःशाखम् ऊर्ध्वमूलम् अधःशाखम् अश्वत्थं प्राहुरव्ययम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि छन्दांसि यस्य पर्णानि यस्तं वेदस वेदवित् यस्तं वेदस वेदवित् ऊर्ध्वमूलम् अधःशाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेदस वेदवित् Translation: The blessed Lord said, "There is a banyan tree which has its roots upward and its branches down, and whose leaves are the Vedic hymns. One who knows this tree is the knower of the Vedas." Hare Krishna.